अभिवादे, अहम अस्मि सुधर्म। अहम अस्मि तेजस। अद्य आवाम अपस्मार रोगस्य विषये अभिनव ज्ञानं प्राप्तुम् इच्छाव। भो तेजस, किम वाग्भट्ट महर्षिणा अष्टांग हृदये अपस्मार रोगस्य निवारणाः प्रदत्ताः? आम, महर्षि वाग्भट्टेन प्रोक्तम् मूर्वा भूतिक भूनिम्ब श्रेयसी सारी वाद्वयैः मदयत्यग्नि निचुलैरेक्षांशैः सर्पिशः पचेत्। शैक्षणिक श्रृंखलायाः अस्याः संस्करणम् एतत् सम्पद्यते अधुना। अभिनव प्रश्नैः सह पुनः उपस्थास्यावः। तावत् पर्यन्तं सर्वे सन्तु निरामया।